जय श्री कृष्ण. दिस व्हिडिओ इज फॉर गीता ऑलिम्पियाड 2025. अध्याय 10वा, विभूती योग. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ दशमोऽध्यायः. श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणाः प्रभवन्न महर्षयः अहमादिर्हि देवानां महर्षिणां च सर्वशः यो मां जवनादि च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थेषु सर्वपापैः प्रमुच्यते. बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं चाभयमेव च अहिंसा समता तुष्टिस्तपोदाने यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः. जय श्री कृष्ण.